कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशुं गधेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तमसीं च चर्मजलजं घण्टासुराभाजनम् शूलं पाशसुदर्शने च ददतिं हस्ते प्रसन्नाननं सेवे शैरिभिमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृताय भद्राय निहता प्रणताय स्मातां नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वरी। ॐ मासाङ्गेभ्यः सपरिवारेभ्यः सायुधेभ्यः सशक्तिकेभ्यः श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाय श्री दुर्गादेव्याय मंत्रपुष्पांजलिं समर्पयामि। बोलिए भगवती मैया की, जगत जननी मैया की, जयकारा शेर वाले दा, बोलो सच्चे दरबार की, सचिया जोत वाली माता तेरी सदा ही जय।